सर्वेभ्यः नमो नमः सुप्रभातं च। अद्य भारतीये नाट्यशास्त्रे उत्तमाङ्गाभिनयं नाम अष्टममध्यायं शृणुमः। ऋषय ऊचुः भावानां च रसानां च समुत्थानं यथाक्रमं त्वत्प्रसादात् श्रुतं सर्वम् इच्छामो वेदितुं पुनः। नाट्ये कतिविधः कार्यस्तज्ञैरभिनयक्रमः कथं वाभिनयो ह्येष कतिभेदश्च कीर्तितः। सर्वमेतत् यथा तत्त्वं कथयस्व महामुने। यो यथाभिनयो यस्मिन् योक्तव्यः सिद्धिमिच्छता। तेषां तद्वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच पुनर्वाक्यं चतुरोऽभिनयान् प्रति। अहं वः कथयिष्यामि निखिलेन तपोधनाः यस्मादभिनयो ह्येष विधिवत् समुदाहृतः। यदुक्तं चत्वारोऽभिनया इति तान् वर्तयिष्यामः। अत्राह अभिनय इति कस्मात् अत्रोच्यते। अभीत्युपसर्गः नीय इत्ययं धातुः प्रापणार्थः। अस्य अभि नी इत्येवं व्यवस्थितस्य एरच् इत्यच् प्रत्ययान्तस्य अभिनय इति रूपं सिद्धम्। एतच्च धात्वर्थवचनेन अवधार्यम्। अत्र श्लोकौ अभिपूर्वस्तु नीन् धातुराभिमुख्यार्थनिर्णये यस्मात् पदार्थान् नयति तस्मादभिनय स्मृतः। विभावयति यस्माच्च नानार्थान् हि प्रयोगतः शाखाङ्गोपाङ्गसंयुक्तस्तस्मादभिनय स्मृतः। चतुर्विधश्चैष भवेन्नाट्यस्याभिनयो द्विजाः अनेकभेदबहलं नाट्यमस्मिन् प्रतिष्ठितम्। आङ्गिको वाचिकश्चैव ह्याहार्यः सात्विकस्तथा ज्ञेयस्त्वभिनयो विप्राश्चतुर्था परिकल्पितः। सात्विकः पूर्वमुक्तस्तु भावैश्च सहितो मया अङ्गाभिनयमेवादौ गदतो मे निबोधत। त्रिविधस्त्वाङ्गिको ज्ञेयः शारीरो मुखजस्तथा तथा चेष्टाकृतश्चैव शाखाङ्गोपाङ्गसंयुतः। शिरोहस्तकटीवक्षः पार्श्वपादसमन्वितः अङ्गप्रत्यङ्गसंयुक्तः षडङ्गो नाट्यसङ्ग्रहः। तस्य शिरोहस्तोरः पार्श्वकटीपादतः षडङ्गानि नेत्रभ्रूनासाधरकपोलचिबुकान्युपाङ्गानि। अस्य शाखा च नृत्तं च तथैवाङ्गुर एव च वस्तून्यभिनयस्येह विज्ञेयानि प्रयोक्तृभिः। आङ्गिकस्तु भवेच्छाखा ह्यङ्गुरः सूचना भवेत्। अङ्गहारविनिष्पन्नं नृत्तं तु करणाश्रयम्। मुखजेऽभिनये विप्रा नानाभावरसाश्रये शिरसः प्रथमं कर्म गदतो मे निबोधत। आकम्पितं कम्बितं च धूतं विधुतमेव च परिवाहितमाधूतमवधूतं तथाञ्चितं निहञ्जितं परावृत्तं उत्क्षिप्तं चाप्यथोगतं लोलितं चेति विज्ञेयं त्रयोदशविधं शिरः। शनैराकम्पनादूर्ध्वम् अधश्चाकम्बितं भवेत् द्रुतं तदेव बहुशः कम्बितं कम्बितं शिरः। निर्देशावाहने चैव भवेदाकम्पितं शिरः। रोषे वितर्के विज्ञाने प्रतिज्ञाने ततर्जने प्रश्नातिशयवाक्येषु शिरः कम्बितमिष्यते। शिरसोरोजनं सम्यक् शनैस्तद्धुतमिष्यते। धृतमारेचनादेत्
विधुतं तु भवेत् शिरः। अनीप्सिते विषादे च विस्मये प्रत्यये तथा पार्श्वावलोकने शून्ये प्रतिषेधधुतं शिरः। शीतग्रस्ते भयाप्ते च त्रासिते ज्वरिते तथा पीतमात्रे तथा मध्ये विधुतं तु भवेत् शिरः। पर्यायशः पार्श्वगतं शिरस्यात् परिवाहितम् आधूतमुच्यते सम्यक् सकृत् उद्वाहृतं तु तत्। साधने विस्मये हर्षे स्मृते चामर्षिते तथा विचारे विहृते चैव लीलायां परिवाहितम् गर्वे चादर्शने चैव पार्श्वस्थूर्ध्वनिरीक्षणे आधूतं तु शिरोज्ञेयम् आत्मसम्भावनादिषु यदधः सकृदाक्षिप्तम् अवधूतं तु तच्छिरः। सन्देशवाहनालाभः सज्ञादिषु तदिश्यते किञ्चित् पार्श्वनतग्रीवं शिरो विज्ञेयमञ्जितं व्याधिते मूर्छिते मत्ते शङ्किते दुःखिते च तत्। उत्क्षिप्तबाहुशिखरं निकुञ्जितशिरोधरं निहञ्जितं तु विज्ञेयं स्त्रीणामेतत् प्रयोजयेत्। गर्वे पाने विलासे च बिम्बोके किलिकिञ्चिते मोट्टायिते कुट्टमिते स्तम्भे माने निहञ्जितम्। परावृत्तानुकरणात् परावृत्तं शिरस्मृतं तत्स्यान्मुखापहरणे पृष्ठतः प्रेक्षणादिषु उत्क्षिप्तं चापि विज्ञेयम् उन्मुखावस्थितं शिरः। प्रांशु दिव्यार्थयोगेषु स्यादुत्क्षिप्तं प्रयोगतः अवाङ्मुखस्थितं चापि बुधाः प्राहुरथो गतं लज्जायां च प्रणामे च दुःखे चाधो गतं शिरः। सर्वतो भ्रमणाच्चैव शिरो लोलितमुच्यते मूर्छा व्याधिमदावेगग्रहनिद्रादिषु स्मृतम्। एभ्योऽन्ये बहवो भेदा लोकाभिनयसंश्रयाः ते च लोकस्वभावेन प्रयोक्तव्या प्रयोक्तृभिः। त्रयोदशविधं ह्येतत् शिरः कर्ममयोदितम् अतः परं प्रवक्ष्यामि दृष्टीनामिह लक्षणम्। कान्ता भयानका हास्या करुणा चाद्भुता तथा रौद्री वीरा च बीभत्सा विज्ञेया रसदृष्टयः। स्निग्धा हृष्ट्वा च दीना च क्रुद्धा दृप्ता भयान्विता जुगुप्सिता विस्मिता च स्थायी भावेषु दृष्टयः। शून्या च मलिना चैव श्रान्ता लज्जान्विता तथा ग्लाना च शङ्किता चैव विषण्णा मुकुला तथा कुञ्जिता चाभितप्ता च जिह्वा च ललिता तथा वितर्कितार्थमुकुला विभ्रान्ता विप्लुता तथा आकेकरा विकोशा च त्रस्ता च मदिरा तथा। षट्त्रिंशद्दृष्टयो ह्येतास्तासु नाट्यं प्रतिष्ठितम् अस्य दृष्टिविधानस्य नानाभावरसाश्रयम् लक्षणं सम्प्रवक्ष्यामि यथा कर्म प्रयोगतः। हर्षप्रसादजनिता कान्तात्यर्थं समन्मथा सभ्रूक्षेपकटाक्षा च शृङ्गारे दृष्टिरिष्यते। प्रोद्वृत्तनिष्टब्धपुटा स्फुर उद्वृत्ततारका दृष्टिर्भयानकात्यर्थं भीताग्नेयभयानके क्रमादा कुञ्चितपुटा सविभ्रान्ताल्पतारका हास्या दृष्टिस्तु कर्तव्या कुहकाभिनयं प्रति। पतितोर्ध्वपुटा सास्रा मन्युमन्थरतारका नासाग्रानुगता सृष्टिः करुणा करुणेरसे यात्वा कुञ्चितपक्ष्माग्रा साश्चर्योद्वृत्ततारका सौम्या विकसितान्ता च साद्भुता दृष्टिरद्भुते। क्रूरा रूक्षारुणोद्वृत्तनिष्टब्धपुटतारका भ्रुकुटी कुटिला दृष्टि रौद्री रौद्ररसे स्मृता। दीप्ता विकसिता क्षुब्धा गम्भीरा समतारका
उद्फुल्लमध्या दृष्टिस्तु वीरा वीररसाश्रया निकुञ्जितपुटापाङ्गा घृणो बप्लुततारका संश्लिष्टस्थिरपक्ष्मा च बीभत्सा दृष्टिरिष्यते नासाग्रसक्ता निमिषा तथाधोभागचारिणी आकेकरपुडा चैव शान्ता दृष्टिर्भवेदसौ रसजा दृष्टयो ह्येता विज्ञेया लक्षणान्विता अतः परं लक्षयिष्ये स्थायि भावसमाश्रयाः व्याकोशमध्या मधुरा स्थितताराभिलाषिनी सानन्दाश्रुकला दृष्टिः स्निग्धेयं रतिभावजा चलाहसितगर्भा च विशत्तारानिमेषिणी किञ्चिदा कुञ्चिता दृष्टिर्हृष्टा हासे प्रकीर्तिता अवस्रस्तोत्तरपुडा यस्यास्तारा जलाविला मन्दसञ्जारिणी दीना साशूगे दृष्टिरुच्यते रूक्षा स्थिरोद्वृत्तपुडा निष्टब्दोद्वृत्ततारका कुटिलभ्रुकुटी दृष्टिः क्रुद्धा क्रोधो विधीयते संस्थिते तारके यस्याः स्थिरा विकसिता तथा सत्त्वम् उद्गिरति दृप्ता दृष्टिरुत्साहसम्भवा विस्फारितो भयपुडा भयकम्पिततारका निष्क्रान्तमध्या दृष्टिस्तु भयभावे भयान्विता सङ्कोचितपुटव्यासा दृष्टिर्मीलिततारका लक्षोद्देशा समुद्विग्ना जुगुप्सायां जुगुप्सिता विमलोद्वृत्ततारा च हृष्टो भयपुडाञ्चिता समा विकसिता दृष्टिर्विस्मिता विस्मये स्मृता स्थायि भावाश्रया ह्येता विज्ञेया दृष्टियो बुधेः सञ्जारिणीनां दृष्टीनां सम्प्रवक्ष्यामि लक्षणम् समतारा समपुडा निष्कम्बा शून्यदर्शना बाह्यार्थाग्राहिणी क्षामा शून्या दृष्टिः प्रकीर्तिता प्रस्पन्दमानपक्ष्माग्रा नात्यर्थमुकुलैः पुटैः मलिनान्ता च मलिना दृष्टिर्विभ्रान्ततारका श्रमात् प्रम्लापितपुडा क्षामान्ताञ्चितलोचना सन्नापतिततारा च श्रान्ता दृष्टिः प्रकीर्तिता किञ्चिदञ्चितपक्ष्माग्रा पतितोर्ध्वपुडा ह्रिया त्रपाधोमुखतारा च दृष्टिर्लज्जान्विता तु सा म्लानभ्रूपुटपक्ष्माया शिथिला मन्दचारिणी क्लमप्रविष्टतारा च ग्लानदृष्टिस्तु सा स्मृता किञ्चिच्चला स्थिरा किञ्चित् उद्गतातित्यगायता मूढा चकिततारा च शङ्किता दृष्टिरिष्यते विषादविस्तीर्णपुडा पर्यस्तान्तनिमेषिणी किञ्चिन्निष्टब्धतारा च कार्या दृष्टिर्विषादिनी स्फुरितश्लिष्टपक्ष्मार्था मुकुलोर्ध्वपुडाञ्जित सुखोन्मीलिततारा च मुकुला दृष्टिरिष्यते आनिकुञ्जितपक्ष्माग्रा पुटैराकुञ्जितैस्तथा सन्निकुञ्जिततारा च कुञ्जिता दृष्टिरिष्यते मन्दायमानताराया पुटैः प्रचलितैस्तथा सन्तापो बप्लुता दृष्टिरभितप्ता तु सव्यथा लम्बिता कुञ्जितपुटा शनैस्तिर्यङ्निरीक्षणैः निगूढा गूढतारा च जिह्मा दृष्टिरुदाहृता मधुरा कुञ्जितान्ता च सभ्रूक्षेपा च सस्मिता समन्मथविकारा च दृष्टिः सा ललिता स्मृता वितर्कोद्वर्तितपुटा तथैवोत्फुल्लतारका अधोमुखविचारा च दृष्टिरेषा वितर्किता अर्थव्याकोशपक्ष्मा च ह्लादार्थमुकुलैः पुटैः स्मृतार्थमुकुला दृष्टिः किञ्चिल्लुलिततारका अनवस्थिततारा च विभ्रान्ताकुलदर्शना विस्तीर्णोत्फुल्लनेत्रा च विभ्रान्ता दृष्टिरिष्यते पुटौ विस्फारितौ यस्या निष्टब्धौ पतितौ पुनः विप्लुतोद्वृत्ततारा च दृष्टिरेषा तु विप्लुता आकुञ्चितपुटापाङ्गः
स्थनिमेषिणी मुहुर्व्यावृत्ततारा च दृष्टिराकेकरा स्मृता विकोशितो भयपुडा प्रोद्फुल्ला चानिमेषिणी अनवस्थिततारा च विकोशा दृष्टिरिष्यते त्रासोद्वृत्तपुडाया तु तथोत्कम्पिततारका सन्द्रासोत्फुल्लमथ्या च त्रस्ता दृष्टिरुदाहृता व्याघूर्णमानमथ्याया क्षामान्दाचितलोचना दृष्टिर्विकसितापाङ्गा मदिरा तरुणे मदे किञ्चिदा कुञ्जितपुडा किञ्चिल्लुलिततारका अनवस्थितसञ्चारा दृष्टिर्मध्यमदे भवेत् सनिमेषा निमेषा च किञ्चिद्दर्शिततारका अधोभागचरी दृष्टिर्अधमेतुमदे स्मृता इत्येवं लक्षिता ह्येता षट्त्रिंशद्दृष्टयो मया रसजा भावजाश्चासां विनियोगं निबोधता रसजास्तु रसेष्वेव स्थायिषु स्थायिदृष्टयः शृणुदप्यभिचारिण्यः सञ्जारिषु यथा स्थिताः शून्या दृष्टिस्तु चिन्तायाम् अभितप्ता विकीर्तिता निर्वेदे चापि मलिना वैवर्ण्ये च विधीयते श्रान्ताश्रमार्ते स्वेदे च लज्जायां लज्जिता तथा अभस्मारे तथा व्याधौ ग्लान्यां ग्लाना विधीयते शङ्गायां शङ्किता ज्ञेया विषादार्थे विषादिनी निद्रा स्वप्नसुखार्थेषु मुकुला दृष्टिरिष्यते कुञ्चिता सूयितानिष्टदुष्प्रेक्षाक्षि व्यथासु च अभितप्ता च निर्वेदे ह्यभिघातादितापयोः जिह्मा दृष्टिरसूयायां जडतालस्ययोस्तथा धृतौ हर्षे च ललिता स्मृतौ तर्के वितर्किता आह्लादेष्वर्थमुकुला गन्धस्पर्शसुखादिषु विभ्रान्ता दृष्टिरावेगे सम्भ्रमे विभ्रमे तथा विप्लुता चापलोन्माद दुःखार्तिमरणादिषु आकेकरा दुरालोके विच्छेदप्रेक्षितेषु च विबोधगर्वामर्षौग्र्यमतिषु स्याद्विकोषिता त्रस्तात्रासे भवेद् दृष्टिर्मदिरा च मदेष्वपि षट्त्रिंशद्दृष्टयो ह्येता यथावत् समुदाहृतः रसजानां तु दृष्टीनां भावजानां तथैव च तारापुडभ्रुवां कर्म गततो मे निबोधत भ्रमणं वलनं पातश्चलनं सम्प्रवेशनं विवर्तनं समुद्वृत्तं निष्क्रामः प्राकृतं तथा एतानि नवकर्माणि ताराकर्मद्विजोत्तमाः शृणुध्वं लक्षणं तावत् साम्प्रतं प्रीतितः स्फुटम् पुडान्तर्मण्डलावृत्तिस्तारयोर्भ्रमणं स्मृतं वलनं गमनं त्रिस्रं पातनं स्वस्तता तथा चलनं कम्बनं ज्ञेयं प्रवेशोऽन्तः प्रवेशनं विवर्तनं कटाक्षस्तु समुद्वृत्तं समुन्नतिः निष्क्रामो निर्गमः प्रोक्तः प्राकृतं तु स्वभावजम् अधीशां रसभावेषु विनियोगं निबोधत भ्रमणं वलनोद्वृत्ते निष्क्रामो वीररौद्रयोः निष्क्रामणं सचलनं कर्तव्यं हि भयानके हास्यबीभत्सयोश्चापि प्रवेशनमिहेष्यते पातनं करुणे कार्यं निष्क्रामणमथाद्भुता प्राकृतं शेषभावेषु शृङ्गारे च विवर्तनं स्वभावसिद्धमेवैतत् कर्मलोकक्रियाश्रयम् एवं रसेषु भावेषु ताराकर्माणि योजयेत् अथात्रैव प्रवक्ष्यामि प्रकारान् दर्शनस्य तु समं साच्यनुवृत्ते चाप्यालोकितविलोकिते प्रलोकितोल्लोकिते चाप्यवलोकितमेव च समतारं च सौम्यं च यद्दृष्टं तत्समं स्मृतं पक्ष्मानुगततारं यत्त्रिस्रं साचीकृतं तु तत् रूपनिर्वर्णनायुक्तम् अनुवृत्तम् इति स्मृतं
सहसा दर्शनं यत्स्यात् तदा लोकितमुच्यते। विलोकितं पृष्ठतस्तु पार्श्वाभ्यां तु प्रलोकितम् ऊर्ध्वम् उल्लोकितं ज्ञेयम् अवलोकितमप्यथः। इत्येष दर्शनविधिः सर्वभावरसाश्रयः। तारागतोऽस्यानुगतं पुटकर्म निबोधत। उन्मेषश्च निमेषश्च प्रसृतं कुञ्चितं समं विवर्तितं सस्फुरितं पिहितं सविताडितं। विश्लेषः पुटयोर्यस्तु स उन्मेषः प्रकीर्तितः। समागमो निमेषस्यादायामः प्रसृतं भवेत्। आकुञ्चितं कुञ्चितं स्यात् समं स्वाभाविकं स्मृतं। विवर्तितं समुद्वृत्तं स्फुरितं स्पन्दितं तथा। स्थगितं पिहितं प्रोक्तं आहतं तु विताडितम्। अथैषां रसभावेषु विनियोगं निबोधत। क्रोधे विवर्तितं कार्यं निमेषोन्मेषणैः सह। विस्मयार्थे च हर्षे च वीरे च प्रसृतं स्मृतम्। अनिष्टदर्शने गन्धे रसे स्पर्शे च कुञ्चितं। शृङ्गारे च समं कार्यम् ईर्ष्यासु स्फुरितं तथा। सुप्तं मूर्छितपातोष्णः धूमवर्षाञ्जनार्तिषु। नेत्ररोगे च पिहितम् अभिघाते विताडितम्। इत्येष रसभावेषु तारकापुटयोर्विधिः। कार्यानुगतमस्यैव ध्रुवोः कर्म निबोधत। इति भारतीये नाट्यशास्त्रे उत्तमाङ्गाभिनयं नाम अष्टमाध्यायस्य प्रथमभागः। भ्रुवादीनां कर्माणि अग्रिमदिने शृणुमः। धन्यवादः।